अथ 62तमः सर्गः। एवमुक्त्वा मुनिश्रेष्ठमरुदम् भृशदुःखितः अथ ध्यात्वा मुहूर्तम् च भगवानिदमब्रवीत्। पक्षौ च ते प्रपक्षौ च पुनरन्यौ भविष्यतः। चक्षुषी चैव प्राणाश्च विक्रमश्च बलम् च ते। पुराणेषु महत्कार्यम् भविष्यम् हि मया श्रुतम्। दृष्टम् मे तपसा चैव श्रुत्वा च विदितम् मम। राजा दशरथो नाम कश्चिदिक्ष्वाकुवर्धनः। तस्य पुत्रो महातेजा रामो नाम भविष्यति। अरण्यम् च सह भ्रात्रा लक्ष्मणेन गमिष्यति। तस्मिन्नर्थे नियुक्तः सन् पित्रा सत्यपराक्रमः। नैरऋतो रावणो नाम तस्य भार्याम् हरिष्यति। राक्षसेन्द्रो जनस्थाने अवध्यः सुरदानवैः। सा च कामैः प्रलोभ्यन्ती भक्ष्यैर्भोज्यैश्च मैथिली। न भोक्ष्यति महाभागा दुःखमग्ना यशस्विनी। परमान्नम् च वैदेह्या ज्ञात्वा दास्यति वासवः। यदन्नममृतम् प्रख्यम् सुराणामपि दुर्लभम्। तदन्नम् मैथिली प्राप्य विज्ञायेन्द्रादिदम् त्विति। अग्रमुद्धृत्य रामाय भूतले निर्वपिष्यति। यदि जीवति मे भर्ता लक्ष्मणो वापि देवरः। देवत्वम् गच्छतोर्वापि तयोरन्नमिदम् त्विति। एष्यन्ति प्रेषितास्तत्र रामदूताः प्लवङ्गमाः। आख्येया राममहिषी त्वया तेभ्यो विहङ्गमा। सर्वथा तु न गन्तव्यमीदृशः क्व गमिष्यसि। देशकालौ प्रतीक्षस्व पक्षौ त्वम् प्रतिपत्स्यसे। उत्सहेयमहम् कर्तुमद्यैव त्वाम् सपक्षकम्। इह स्थस्त्वम् हि लोकानाम् हितम् कार्यम् करिष्यसि। त्वयापि खलु तत्कार्यम् तयोश्च नृपपुत्रयोः। ब्राह्मणानाम् गुरूणाम् च मुनीनाम् वासवस्य च। इच्छाम्यहमपि द्रष्टुम् भ्रातरौ रामलक्ष्मणौ। नेच्छे चिरम् धारयितुम् प्राणांस्त्यक्ष्ये कलेवरम्। महर्षिस्त्वब्रवीदेवम् दृष्टतत्त्वार्थदर्शनः। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये किष्किन्धाकाण्डे 62तमः सर्गः।